परमात्मने नमः अथ प्रथमः स्कन्धः अथ प्रथमोऽध्यायः जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिज्ञः स्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूटयः तेजुवारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मः प्रोद्धितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सदियोरिद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका नैमिषे निमिषक्षेत्रे ऋषयः शौनकादयः सत्रं स्वर्गाय लोकाय सहस्रसममासत तैकदा तु नयः प्रातर्हृत हुता नयः सत्कृतं सूतमासीनं ऋषयूचुः त्वया खलु पुराणानि सेतिहासानि च नघ आख्यातान्यप्यधीतानि धर्मशास्त्राणि अन्युत यानि वेदविदां श्रेष्ठो भगवान् वादरायणः अन्ये च मुनयः सूता परावरविदो विदुः वेत्थत्वं सौम्य तत्सर्वं दत्ततस्तदनुग्रहात् ब्रूयुः स्निग्धस्य शिष्यस्य गुरवो गुह्यमप्युत तत्र तत्राञ्जसायुष्मन्भवता यद् विनिश्चितं पुंसामेकान्ततः श्रेयः स्तनः शंसितुमर्हसि प्रायेणाल्पायुषः सभ्य कलावस्मिन् युगे जनाः मन्दः सुमन्दमतयो मन्दभाग्याभिुपद्विताः भूरिणी भूरिकर्माणि श्रोतव्यानि विभागशः अतः साधोऽत्र यत्सारं समुद्धृत्य मनीषया ब्रूहिणः श्रद्दधानानां येनात्मा सम्प्रसीदति सुत जानासि भद्रं ते भगवान् सात्वतां पतिः देवक्यां वसुदेवस्य जातो यस्य चिकीर्षया तन्नः शुश्रूषमाणानाम् अर्हस्यङ्गानु यस्यावतारो भूतानां क्षेमाय च भवाय च आपन्नः संस्कृतिं घोरां यन्नाम गृणन् ततः सद्योच्चेत यद्विवेति स्वयं भयं यत्पादसंश्रयाः सूत मुनयः प्रशयमायनाः सद्यः पुनन्त्युपस्पृष्टाः स्वर्धुन्या तु नु सेवया को वा भगवतस्तस्य पुण्यश्लोके शुद्धिकामो न श्रीरुयाद्यशः कलिमलापहं तस्य कर्माणि दाराणि परिगीतानि सूरिभिः ब्रूहिणः श्रद्धधानानां लीलया कलाः अथाख्या हि हरेणवतारः शुभा लीला स्वादु स्वादु सहरा वयं तु न विप्याम उत्तमश्लोकविक्रमे यत् शृण्वतां स्वादु स्वादुपदे पदे कृतवान् किरवीर्याणि सह रामेण केशवः अतिमर्त्यानि भगवान् गूढः कपटमानुषः कलिमागतमाज्ञाय क्षेत्रेऽस्मिन् वैष्णवे वयम् आसीनादि

मैशियोपाख्याने प्रथमः ॐ कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः ॐ श्रीकृष्णार्पणमस्तु ॐ श्रीहरये नमः